शुक्लांबरधरं विष्णुं दशि प्रणतपिजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तके ओं भूः सर्वभूतहितप्रदायै नमः श्रद्धायै नमः विभोद्यै नमः सुरभ्यै नमः परमात्मिकायै नमः पादे नमः पद्मालकायै नमः सुजगे नमः स्वाहायै नमः सुधायै नमः सुधायै नमः धन्यायै नमः हिरण्मय्यै नमः लक्ष्मी नमः नित्यपुष्टायै नमः विभावर्यै नमः आदित्यै नमः दित्यै नमः दीप्तायै नमः वसुधायै नमः वसुधारण्यै नमः कमलायै नमः कान्तायै नमः कामाक्षी नमः क्षीरोदसंभवायै नमः अनुग्रहप्रदायै नमः बुद्धगे नमः अशोकायै नमः अनघायै नमः हरिवल्लभायै नमः अमृतायै नमः दीप्तायै नमः लोकशोकविनाशिन्यै नमः धर्मरलिगायै नमः करुणायै नमः लोकमात्रे नमः पद्मप्रियायै नमः पद्महस्तायै नमः पद्माक्षे नमः पद्मसुन्दर्यै नमः पद्मोद्भवायै नमः पद्ममुख्ये नमः पद्मनाभप्रियायै नमः रमायै नमः पद्ममालाधरायै नमः देव्यै नमः पद्मिन्यै नमः पद्मगन्धिन्यै नमः पुण्यगन्धायै नमः सुप्रसन्नायै नमः प्रसादाभिमुख्यै नमः चन्द्रवदनायै नमः चन्द्ररूपायै नमः चन्द्रसहोदर्यै नमः चतुर्भुजायै नमः इन्दिरायै नमः इन्द्रशीतलायै नमः आह्लादजनन्यै नमः पुष्ट्यै नमः तुष्ट्यै नमः शुभायै नमः हिरण्यप्राकारायै नमः समुद्रतनगायै नमः जगायै नमः मङ्गलादेव्यै नमः विष्णुवक्षस्थलस्थितायै नमः विष्णुपत्यै नमः प्रसन्नाख्यै नमः धूर्वामस्तद्देवानामसि तस्मितमं प्रप्रतमं दुष्टतमं मह्नितमं देवहोतममः प्रथमसि अविर्धानन्द्रगम्ह समाह्वार्मितुम् आगाव अग्मन्नतभद्रमक्रन् कीतन्तगोष्ठैर्णयन् तस्मै प्रजापतिः पुरुरूपायः इन्द्राय पूर्वेरुषुसादहानाः इन्द्राय व्यणैर्णदेति शिक्षति उपेद्यतादिनः सम्मषायति भूयो भूयो ऋगिमितस्य वर्धयन् अभिन्ने खिल्लेन तथादिदेवकम् अतानसन्तेन तथादितस्करः नैनामित्राव्यथिरादिदर्शति देवागत्यगाधरतिदेवताविता योगित्वाभिस्तुते गोपतिः नवा अर्वारेण कुकाटोऽश्नुते न सद्यस्कृतत्रमुपयन्दिता अभि ऋगायमभयन्तस्य ता अनु गावामर्त्यस्य विचरन्ति गिज्जनः गावा भगो गावगिन्द्रो मे अर्थात् गावः स्वामस्य प्रथमस्य भक्षः इमाया गावस्य जनासिगिन्द्रः इत्था मे ध्यता मनसा दिवीन्द्रम् योजं गावा मे जगथा प्रसञ्जिते आश्लीलं चित्तन्नथा सुप्रतीकम् भद्रं ग्रहं गृह्णभद्रवादः बृहद्वा भगवच्यते भासु प्रजापतिस्तोजवसकं विशन्ति